श्री विष्णू सहस्रनाम श्री विष्णू सहस्रनाम आपल्यापर्यंत कसे आले तर पितामह भीष्म यांच्यामुळे ते आपल्याला प्राप्त होऊ शकले युद्धभूमीवर अर्जुनाच्या बाणाच्या शेअरवर पडल्या पडल्या श्री पितामह भीष्माने श्रीकृष्ण व पाच पांडव जवळ येताच श्री, श्री विष्णूच्या हजार नावा नावे उच्चारण्यास ना सुरुवात केली श्री कृष्णासोबत धर्मराज युधिष्ठिर होते त्यांनी मानव कल्याणासाठी पुन्हा त्याचा उच्चार केला व श्रीव्यासांनी ते लिहिले असल्याचा संदर्भ आढळतो श्री विष्णू सहस्रनामाचे पठन करण्याची महिमा अगाध आहे श्री हरिविष्णूच्या हजार नावाच्या स्मरण करण्याने मनुष्याचे सर्व पातक नष्ट होऊन त्याला आयु विद्या यश बल प्रेम धन संपन्नता सफलता आरोग्य व सौभाग्य लाभते ॐ नमो भगवते वासुदेवाय नमः श्रीविष्णुसहस्रनामम् ॐ विश्वं विष्णुशवषट्कारो भूतभव्यभवत्प्रभो भूतकृतभूतभृतभावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्ताना परमं गति अव्ययं पुरुषं साक्षी क्षेत्रज्ञो अक्षरैव च योगो योगविज्ञानेता प्रधानो पुरुषेश्वरा नारसिंहवपु श्रीमानं केशवः पुरुषोत्तमः सर्वशर्वशिवस्तानुभूतादीनीधियव्यः शम्भवो भावनो भर्ता प्रभवा प्रभुईश्वरः स्वयम्भूशम्भुरादित्य पुष्पराक्षो महास्वना अनादीनीधनो धाता विधाता धातुरुत्तमा अप्रमेयो ऋषिः पद्मनाभो अमरप्रभो विश्वकर्मा मनुस्त्वष्टा स्वाशिष्टास्ता विरोद्धृ अग्रह शाश्वतो कृष्णा लोहिताक्षो प्रतर्दनः प्रभुतो त्रिगुहं धामं पवित्रं मंगलं परम् ईशानः प्राणदा प्राणो ज्येष्ठश्रेष्ठ प्रजापति हिरण्यगर्भो भूगर्भो माधवो मधुसूदना ईश्वरो विक्रमो धन्वी मेधावी विक्रमक्रमा अनुत्तमो दुराध्यक्षा कृतज्ञो कृत्यात्मवान् सुरेशा शरणं शर्मं श्री विश्वरेता प्रजाभ्रवा अहं संवत्सरो व्यालं प्रत्यया सर्वदर्शनः अजस्सर्वेश्वरं सिद्धिरिद्धि सिद्धि सर्वादि अच्युतः वृक्षाकपि सर्वयोगविनिःसृतः वसु वसु सुमनः सत्यः समानात्मा सन्नितः समः अमोघपुण्डरी काक्षो वृष्वकर्मा वृषाकृती रुद्रो बहुशिर्वा ब्ररुविश्वयोनिश्रुचिस्रवा अमृतो शाश्वतोस्तानो वरारोहो महातपा सर्वगा सर्वविद्वाभानु विश्वकासेनो जनार्दना वेदो वेदविद अव्यङ्गो वेदाङ्गो वेदवित् कवि लोकाध्यक्ष सुराध्यक्षो धर्माध्यक्षो कृता चतुरात्मां चतुर्व्यूहं चतुर्दृष्टां चतुर्भुजा भ्रासिनो भ्रौजनो भोक्ता सहिष्णो जगदाद्विजा अनघो विजयो जेता विश्वयो नु उपेन्द्रो वामनो प्रांशु अमोघो सुचिरोर्जिता अतीन्द्रो संग्रहो सर्वा नियमो यमा वेदो वेदः सदा योगी वीरः माधौ मधु अतिइन्द्रयो महामायो महोत्साहो महाबला महार्बुद्धिर्महावीर्यो महाशक्तिर्महादुति अनिर्देशो वपु श्रीमानम् अमेयात्मा महाद्रिदृकः महेश्वासो महीर्भर्ता श्रीनिवासो सन्तागति अनिरुद्धो सुरानन्दो गोविन्दो गोविन्दापति मरीचीदमनोहं हंसासु पर्णो भुजगोत्तमा हिरण्यनाभासु तपा पद्मनाभा प्रजापति अमृतो सर्वदृक्सिंहं सनधाता सन्धिमानस्थिरः अजो दुर्मशनो स्वाता विश्रुतात्मा सुरारिः गुरुगुरुत्तमो धामा सत्यसत्यपराक्रमः निमिषोऽनिमिषा स्वर्गी वाचस्पति उदारधी अग्रणी ग्रामणी श्रीमान् न्यायो नेता समीरना सहस्रमूर्था विश्वात्मा सहस्राक्ष सहस्रपात् आवर्तनो निवृत्तात्मा संवृत्तो सम्प्रमप्रदर्नः अहं संवर्तको वहीम् अनिलो धनिर्धरः सुप्रसादो प्रसन्नात्मा विश्वद्रुक् विश्वभोकविभु स्वकत्कसकृत्ता साधुजवनो नारायणो नरः असङ्ख्येयो अप्रमेयात्मा विशिष्टाशिष्टकृतशुचि सिद्धार्थसिद्धसङ्कल्पा सिद्धिदा सिद्धिसाधनः वृषा हि भूषभो विष्णुवृषपर्व वृषोदरा वर्घनो वर्वमानस्य विविक्ति श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वासुदो वसु नैकरूपो बृहद्रूपं विपिश्विष्टं प्रकाशना ओजो तेजदुतिध्वर्वा प्रकाश आत्मा प्रतापना रुद्रस्पष्टाक्षरो मन्त्रो चन्द्राक्षु भास्करा श्रुती अमृतां सुरेश्वरा औषधा जगता सेतु सत्यधर्मपराक्रमः भूतभव्यभो नातं पवनो अनलः कामः कामकृतं कान्तं कामः कामप्रदा प्रभो युगादिकृतयुगावर्तोऽनेकमायो महाशनः अदृशो व्यक्तरूपश्च सहस्रजितानन्तजितः इष्टो विशिष्टविशिष्टेष्टा श्रीखण्डिनसुहो वृषा क्रोधः क्रोधकृतकर्ता विश्वबाहुमहीधरा अच्युतो प्रार्थितो प्राणा प्राणदो वासवानुजः अपामो निधिरिनिष्ठानम् अप्रमाता प्रतिष्ठितः स्कन्द स्कन्दाधरो धुर्या वरदो वायुवाहनः वासुदेवो बृहद्भानु आदिदेवो पुरन्दरा अशोकतारुनातारा शूरशौरीजनेश्वरा अनुकुलो शतावर्ता पद्मीपद्मनी भेक्षणः अरविन्दाक्षं पद्मगर्भं शरीरभृता रुद्रो वृद्धात्मा महाक्षो गरुडाध्वजा अतुलो शरभो भीमा समयज्ञो हवि हरि सर्वक्षण लक्षण्यो लक्ष्मीव संबंधी जयं जो रोहि तो मार्गो हेतु दामोदरा सह महीधरो महाभागो वेगवान अमिताशनः उद्भो क्षोभनो देवो श्रीगर्भो परमेश्वरः करन्नकारन्नङ्कर्ता वीकर्ता गहनो गुहुं व्यवसायो व्यवस्थाना संस्थानास्तानदो ध्रुवा परदृष्टिपरं स्पष्टं तुष्टं पुष्टं सुवेक्षणः रामो विरामो वी वीरजो मार्गो नीयो नयो अनयः वीरः श्रेष्ठा धर्मो धर्मविद्युत्तमः वैकुण्ठः कण्ठपुरुषं प्राणं प्राणदा प्रणवापृथुः हिरण्यगर्भो क्षत्रुज्ञो व्याप्तो वायुरदोक्षजः ऋतु सुदर्शनं कालं परमेष्टि परिग्रह उग्रसंवत्सरो दक्षो विश्रामो विश्वदक्षिणः बीजवेययम् अर्थो अनर्थो महाकोशो महाभोगो महाधना अनिर्विन्नो स्वशिष्टो भूधर्मा यूपो महामहका नक्षत्रनेमिनक्षत्री क्षमक्षामाहि सहिमनः यज्ञयजो महेजक्षं क्रतुं सत्रं सन्तागती सर्वदर्शीमुक्तात्मा सर्वोज्ञोनानुमुत्तमः श्रुवर्तो सुमुखा सूक्ष्मं सुघोषा सुखदा सूृदय मनोहराजितं क्रोधो वीरबाहुर्विदारणः स्थापना व्यव्यस्तावो नापो नेतात्मानेककर्मकृतम्

भूरि दक्षिणः सोमपो अमृतप्पः सोमः सत्तमः वीनयो जयः सत्यसन्दोदाचार्यसान्त्वन्तापती जीवो विनियता साक्षी साक्षि अमितविक्रमः अम्बो निरुध्नन्तात्मा महोदी क्षयोऽन्तकः अर्जो महार्यसम्भाव्यो जीतमित्र प्रमोदनः आनन्दो नन्दनानन्दा सत्यधर्मा त्रिविक्रमः महर्षिकपिलाचार्यं क्रुतज्ञो मे द्विप्रती त्रिवदस्त्रिददाक्षंक्षो महाशृङ्गं कृतां कृतम् हो गोविन्दो सुनैकनकाङ्गनी गुह्यो गम्भीरो गहनो गुप्तशर्वं द्वदादरः वेधासाङ्गौ जिता कृष्णो दृढसङ्कर्षणोच्युतः वरुणो वारुणो वृक्षा पुक्षराक्षो महामनः भगवान् भगवानन्दीवनमाली हलायुधः आदित्यो ज्योतिरादित्यो सहिष्णुगतिसन्तमः ृद्धारण द्रविणोप्रदः द्विसृक्कं व्यासो वाचस्पति अयोनिजः त्रिसामा सामा निर्वाणा भेजशाभिषकः संन्यासकृतं क्षमं शान्तो निष्ठा शान्तिपराय शुभाङ्गशान्तिदा सृष्टा कुमुदो कुमलेशयः गोहितो गोपितर्गोर्ता वृषभाक्षो वर्ण्षब, वृक्षप्रियः अनिवृत्तो निवृत्तात्मा संक्षेप्ता क्षेमकृतशिवा श्रीवत्सल्लाक्षो श्रीवास श्रीपति श्रीमन्तावरः श्रीगं श्रीसं श्रीनिवासं श्रीनिधि श्रीविभावनः श्रीधरा श्रीकरः श्रेया श्रीमानं लोकत्रयाश्रयः स्वक्षसङ्गसक्तानन्दो नन्दिर्ज्योतिर्गणेश्वरा विजयात्मा धे विधेयात्मा सङ्कर्ति उद्दीर्ण संकृतं क्षूरं क्षीश्रं शाश्वतं स्थिरं भूषयो भूषणो भूतिर्विशोकशोकनाशनः अचिन्नानर्चितो कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरत्था प्रद्युम् नोमित विक्रमः कालनेमि वीरः शौरी शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशा केशवा केशिया हरिः कामदेवो कामपाल कामिकान्तकृताङ्गमः अनिर्दोषो प्रभु विष्णुः न्तो धनञ्जयः ब्रह्मणो ब्रह्म कृतब्रह्म ब्रह्म ब्रह्मविवर्धनः ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मण प्रिया महाकर्मो महाकर्मा महातेजा महोरगा महाक्रम महायज्वा महायज्ञो महावी सत्यसत्त्वस्प्रियस्वस्तोत्रं स्तुतिस्तोत्राणप्रिया पूर्णपुरयित्ता पुण्यं पुण्यकीर्तिरनामयः मनोज स्तिस्त्वकरो वसुरेता वसुप्रदा वसुप्रदो वासुदेवो वासुदेवोऽसुवर्षि सुमनाहविं सद्गति सकृति सत्ता सद्भुति सत्परायणा सूरसेनो यदुश्रेष्ठा सन्निवासो सुयामुनः भूतवासो वासुदेवो सर्वाशो सुनिलया अनलः दर्पः दर्पदो ध्रुता दुर्धरो अथापराजितः विश्वमूर्तिर्महामूर्तिर्दीपमूर्तिरमूर्तिमान् अनेकमूर्तिर्व्यक्तशतमः मूर्तिशताननः एको नैकसहा कङ्कितपद्मनुत्तमः लोकबन्धुलोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गो चन्दनाङ्गदी वीरः विषमं वी शून्यो द्रुताक्षी रक्षलक्षला अमानीमानदो मानो लोकस्वामी त्रिलोकद्रुकं सुमेधा मेधयो धन्यं सत्यमेधाधराधरा तेजो वृषो धुतिवा सर्वशस्त्रृता वरा प्रग्रहो निग्रहो व्यग्रो नैक श्रृंगो गदाग्रजा चतुर्मूर्तिम चबा चतरूहम चतुर्गती चुरात्म चतुर्भ समावर्तो समावर्तोऽनिवृत्तात्मा दुर्जयो दुरातिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभाङ्गो लोकसारङ्गो श्रुतं सुवर्धनः इन्द्रकर्मा महाकर्माकृत कर्माकृताङ्गमः क्रुता कर्मा उद्धवा सुन्दरौ शुन्दो रत्ननाभा सुलोचनः अर्को वाचस्वना शृङ्गिं जयन्ता सर्वविजयै सुवर्णबिन्दुरक्षोभ्या सर्ववागेश्वरेश्वरा महाहर्गो महागर्तो महाभूतो महानिदा कुमुदो कुन्दरा कुन्दं पर्जनं पावनो अनिलः अमृताक्षम् अमृतप्रप्युः सर्वज्ञो सर्वतोमुखः सुलभा सुव्रता सिद्धु शत्रुजिस्वत्रोतापनः न्यग्रहो औदुम्बरोः शश्वस्ता चानुरान्ध्रनि पुषन्दनः सप्तजिह्वा सप्त सप्तेदा सप्तवानः अमृतिर्न नगो अंचिट भयकृत भयनाशन अनुबृहत्तकृष्यो स्थूलो ब्रू न ब्रूणो महान् अधृतो स्वधृता श्वाश्वा प्रागंक्षो वंश वर्धनः भारभृतकथितो योगी योगिशा सर्वकामदा आश्रमो श्रवणाश्रामं सूपर् नो वायुवाहनः धनुर्धरो धनुर्वेदा दण्डो दमयता दमः अप्रजिता सर्वसंहो नियन्ता नियमो यमः सत्यवान सात्विकीं सत्यम् सत्यधर्मपरायणः अभिप्रायो प्रियार्यो अर्यं प्रियकृतं प्रीतिवर्धनं विहाया सा गतिर्ज्योति सुरुचित्तरभृतं विभूर् रविर्विवर्चना सूर्यो सविता रविलोचनः अनन्तो भूत भुक्तोक्ता सुखदो नैकजोग्रहा ग्रजः अनिरुन्नौ सदा मर्षि सनात् सनातनतमः कपिला कपिर्वव्यः सत्विदा सत्विकृत सत्वि सत्वि भूकस्वस्ति दक्षिणः अरौद्रौकुण्डली चक्रीविक्रमी जितशासनः शब्दातीतशब्दसः शिशिरे शर्वरिकरः अक्रुरोपेक्षलो दक्ष दक्षिणाश्रमिन्यावरः विदुत्तत्मा वीतभय्या पुण्यश्रवणकीर्तनः उदार्णो दुष्कृते ह्यो पुण्यो दुःस्वप्ननाशनः वीरः लक्षणा सन्तो जीवना पर्यवस्थितः अनन्तरूपोऽनन्तश्री गीतमन्योभयापवः चतुरभ्यो गम्भीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्भो लक्ष्मी ीरो रुचिनागन्धः जननो जन्म जन्मादि भीमो भीमपराक्रमः अधारनीलयोधात्मा पुष्पहासा प्रजागरः ऊर्ध्वा सत्पथा चारा प्राणदा प्राणवः प्रणः प्रमाणं प्राणनीलया प्राणभूता प्राणजीवनः सत्त्वतत्त्वविदेकात्मा जन्म मृत्युजरातिगः भूर्भुवशस्तुस्तारं सविता पितामह यज्ञो यज्ञप्रतिर्यज्ञवा यज्ञाङ्गो यज्ञवाहनः यज्ञकृतयज्ञकृत यज्ञ यज्ञभूक यज्ञसाधनः यज्ञान्तकृतयज्ञगुह्यमनाद एव च आत्मयोनिश्व गायनः देवकीनन्दनं दृष्टाक्षीतिशापापनाशनः शङ्ख बृनन्दीचक्री शङ्ख गन्द्वाधरैकदाधरः रथाङ्गपानिरक्षो भो सर्वप्रवर्णायुधः प्रहरणायुधा ओं नम वनमाली गति शाङ्खि शङ्कि चक्री च नन्दकी श्रीमन्नारायणो विष्णु वासुदेवोऽभिरक्षतु वनमालीगदि शाङ्खी शङ्खी चक्रीचनन्दकी श्रीमन्नारायणो विष्णु वासुदेवोऽभिरक्षतु वनमालीगदीशाङ्खी शङ्खीचक्रीचनन्दकी श्रीमन्नारायणो विष्णुवासुदेवोभिरक्षतु ॐ नमो वासुदेवोऽभिरक्षतु इति श्रीविष्णुसहस्रनाम सम्पूर्णम् श्रीविष्णुदेवार्पणमस्तु शुभं भवतु